Gurupyo Namaha. Welcome to your Divine Prayers channel. Let's chant together Sanskrit sloka with ease. For beginners who want to learn to chant this sloka can go through the link given in the description box. Today we will chant Sriman Narayaniyam, composed by Melpattur Narayana Bhattadri, who was a great devotee and scholar from Guruvayur, Kerala. Chanting Narayaniyam is believed to provide benefits like deepened spiritual connection with Lord Vishnu, reduced stress, improved mental well-being, a sense of peace and contentment, potential healing from physical ailments, and overall spiritual growth due to the devotional nature of the text, which narrates stories and praises of Lord Vishnu. Chaturdham Dasakam, Yoga and its Attainment. Kalyata mama kurushvatavatim, kalyate bhavadupasanam yaya, spashtam ashtavidayogacharyaya, pushtaya shutavatushtimapnuyam. ब्रह्मचर्यदुढतादिभिर्यमैः आप्लवादिनियमैश्च पाविताः कुर्महे दुडममी सुखासनं पङ्कजाढ्यमपि वा भवत्पराः तारम् अन्तरनुचिन्त्य सन्ततं प्राणवायुम् अभियम्य निर्मलाः इन्द्रियाणि विषयात् अतापहृत्यास्महे भवदुपासनोन्मुखाः अस्फुटेव पुषिते प्रयत्नतो धारयेम दिशनां मुहुर्मुहुः तेन भक्तिरसम् अन्तरार्द्रताम् उद्वहेम भवदङ्घ्रिचिन्तकाः विस्फुटावयवभेदसुन्दरं त्वत्वपुः सुचिरशीलनावसात् अश्रमं मनसि चिन्तयामहे ध्यानयोगनिरताः त्वदाश्रयाः ध्यायतां सकलमूर्तिमीदृशीम् उन्मिषन्मधुरतारुतात्मनां सान्द्रमोदरसरूपमान्तरं ब्रह्मरूपम् अयितेव भासते तत्समास्वदनरूपिणीं स्थितिं त्वत्समाधिमयि विश्वनायक आश्रिताः पुनरतः परिच्युतौ आरभेमहि च धारणादिकम् इत्थम् अभ्यसननिर्बलोलसत् त्वत्परात्मसुखकल्पितोत्सवाः मुक्तभक्तकुलमौलितां गताः सच्चरेम सुखनारदादिवत् त्वत्समाधिविजयेतु यः पुनः मंशुमोक्षरसिकः क्रमेण वा योगवस्यम् अनिलं षडाशायैः उन्नयत्यजसुषुम्नयासनैः लिङ्गदेहमपि सन्त्यजन्नतो लीयते त्वयि परे निराग्रहः ऊर्ध्वलोककुतुकीतुमूर्धतः सार्धमेव करणैर्निरीयते अग्निवासरवलर्क्षपक्षगैः उत्तरायणजुषा च दैवतैः प्रापितो रविपदं भवत्परः मोदवान् ध्रुवपदान्तमीयते आस्थितोतमहरालये यदा शेषवक्त्रविलोचनोत्तमः
वक्त्रदहनोष्मनाद्यते ईयते भवदुपाश्रयस्तदा वेदसः पदम् अतः पुरैव वा तत्र वा तव पदे तवावसन् प्राकृतप्रलययेति मुक्ततां स्वेच्छया खलु पुरापि मुच्यते संविभिद्य जगदण्डम् ओजसा तस्य च क्षितिपयो महोनिलद्यो महत्प्रकृतिसप्तकावृतीः तत्तदात्मकतया विसन्सुखी याति ते पदम् अनावृतं विभो अच्छिरादिगतिमीदृशीं व्रजन् विच्युतिं न भजते जगत्पते सच्चिदात्मका भवद्गुणोदयान् उच्चरन्तम् अनिलेश पाहि माम् ॐ तत्सदिति श्रीमन्नारायणीये चतुर्थं दशकं समाप्तम् यदक्षरपदभ्रष्टं मात्राहीनं तु यद्भवेत् तत्सर्वं क्षम्यतां देव श्रीकृष्ण नमोऽस्तु ते विसर्गबिन्दुमात्राणि पदपादाक्षराणि च न्यूनानि चातिरिक्तानि क्षमस्व श्रीकृष्ण अन्यथा शरणं नास्ति त्वमेव शरणं मम तस्मात् कारुण्यभावेन रक्ष रक्ष श्रीकृष्ण. Let's chant together Hare Krishna Mahamantra 3 times for the welfare of all living beings. Hare Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare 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 Krishna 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 Hare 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 Rama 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 Hare Hare. Hope you could follow along with me in chanting this sloka. More in queue. If you enjoyed this video, please like, share and click on the bell icon to subscribe and show your support.